केन्द्रीय गृह सचिवेन पर्वतीय पर्यटनस्थलेषु कोरोना प्रसारम् अवरोद्धुं प्रदेश प्रशासनस्य प्रयासानां समीक्षा कृता। कोरोना संक्रमणस्य द्वितीय तरंगस्य मन्दगतिम् अभिलक्ष्य जनानां स्वच्छन्दता चिन्तनीया। प्रदेश प्रशासनेभ्यः कोरोना संक्रमणस्य प्रसारं प्रतिरोद्धुं दृढ प्रयासान् कर्तुम् उक्तम्। गृहमन्त्री अमित शाह गुजरातस्य त्रिदिवसीय यात्रायामस्ति। अमित शाह अद्य अहमदाबादे तदनन्तरं तत्समीपे जलवितरण परियोजनानां तथा च पश्चिमी रेलवे परियोजना सहितम् अन्य परियोजनानाम् उद्घाटनं करिष्यति। उत्तर प्रदेशे त्रिस्तरीयं स्थानीय निर्वाचनं सम्पन्नम्। उच्च सुरक्षा सहितं 670-400 आसनेभ्यः मतदानानि जातानि। भारतीय जनता दलेन निर्वाचने अद्भुतं विजयम् उद्घोषितम्। एश्ले बार्टी विम्बल्डन् प्रतिस्पर्धायाः महिला एकल स्पर्धां विजितवती। अन्तिमे चरणे कठोर संघर्ष पश्चात् चेक गणराज्यस्य कैरोलिना पिस्लोकोवा पराजिता। पुरुष एकलस्य अन्तिमे चरणे विश्वस्य प्रथमस्थानीयः प्रतिस्पर्धी नोवाक जोकोविच इत्यनेन सह प्रथमवारम् अन्तिमं चरणं समाप्तस्य इटली देशस्य मोटेयो बेरोटनी इत्यस्य स्पर्धा। इंग्लैंड इटली देशयोर्मध्ये यूरो चषक प्रतिस्पर्धायाः पुरस्कारी संघर्षः। 55 वर्षानन्तरं महत्याः प्रतियोगितायाः अन्तिमचरणे प्राप्तस्य इंग्लैंड देशस्य दृष्टि यूरो चषक पुरस्कारे। तत्रैव 33 प्रतिस्पर्धासु इटली देशस्य आकांक्षा यूरो पुरस्कारं विजेतुमस्ति। अर्जेंटीना ब्राजील देशयोर्मध्ये कोपा अमेरिकायाः पुरस्कारी स्पर्धा प्रवर्तमाना। एंजल डी मारिया इत्यस्याः लक्ष्येन अर्जेंटीना देशेन प्रथमार्धांशे 1-0 वृद्धिः सम्प्राप्ता। अभिवादये, अहमस्मि अनिता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। कोरोना संक्रमणस्य प्रसारम् अवरोद्धुं पर्वतीय संस्थात्र पर्यटन प्रदेशैः उत्पाद्यापितानां चरणानां विस्तृतं समीक्षोपवेशनं केन्द्रीय गृह सचिवेन विहितम्। उपवेशने कोरोना प्रबन्धन सम्बद्धाः सर्वे पक्षाः चर्चिताः। अस्मिन् गोवा, हिमाचल प्रदेश, केरल, महाराष्ट्र, राजस्थान, तमिलनाडु, उत्तराखण्ड, पश्चिम बंगाल प्रदेशेषु सूच्यौषधीकरणस्य प्रतिरोधबन्धनस्य च समीक्षा जाता। केन्द्रीय गृह सचिवेन उक्तं यत् द्वितीय तरंगः अपरिसमाप्ता, अतः पर्यटन सम्बद्धाः प्रदेशाः संक्रमण प्रसारम् अवरोधाय कठोरतां वर्धेरन्। प्रदेशाः सुनिश्चितं कुर्युः यत् जनाः सम्यक् रूपेण मुखावरोधं दद्युः, शारीरिक दूरतायाः पालनं कुर्युः, कोरोना संक्रमणावरोधनाय उपयुक्तं व्यवहारं कुर्युः। सहैव संभावित आक्रमण अभिलक्ष्य ग्राम्यस्तरात् उपनगरेषु आदिवासी क्षेत्रेषु स्वास्थ्यतन्त्रं सशक्तीकर्तुं तथा च सज्जाः तीव्रं कर्तुं बलं प्रदत्तम्। देशे कोरोनां प्रतिकर्तुं प्रदेश प्रशासनं केन्द्र प्रशासनं च स्वस्तरे प्रत्येकं प्रयासं कुरुतः। गत 24 होरासु 66,700,224 नूतनानि प्रकरणानि समागतानि। तत्रैव 54,200,545 संक्रमिताः स्वस्थाः अभवन्। अनेन सह देशे सक्रिय प्रकरणानां संख्या 63,55,000,4 जाता। स्वस्थानां विवर्ध्य प्रायः 97% अभवत्। कोरोना विरुद्धं सूच्यौषधाभियाने भारतं तीव्रगत्या प्रवर्धते। केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्रालयानुसारं राष्ट्रव्यापी सूच्यौषधाभियाने देशे अद्यावधि 3,70,110,750,00,37 कोटिमिताः सूच्यौषधयः प्रयुक्ताः। तत्रैव 18 वर्ष देशीयतः 44 वर्षीय आयुवर्गस्य 1,50,472,75 लक्ष संख्याकाभिः लाभार्थिभिः शनिवासरे कोरोना विषाणोः सूच्यौषधे प्रथमम् औषधं गृहीतम्।
भारतं कोरोना संक्रमणं विरुध्य सशक्तीकर्तुं विश्वस्य सर्वाधिकं बृहत् सूच्यौषधि अभियानं सञ्चालयति। सूच्यौषधाभियानस्य 670-उत्तरैकशततमे दिवसे सायंकाल 7:00 34 लक्षाधिकाः सूच्यौषधयः प्रदत्ताः। गृहमन्त्री अमित शाह गुजरातस्य 3 दिवसीय यात्रायाम् अस्ति। अमित शाह प्रदेशस्य भोपाल क्षेत्रं प्रति गमिष्यति। तत्र एकस्य पुस्तकालयस्य नगरनिकाय केन्द्रस्य च उद्घाटनमपि करिष्यति। भोपालः अमित शाहस्य लोकसभा निर्वाचनक्षेत्रं गान्धीनगरे आयाति। अमित शाह अहमदाबादे अथ च तस्य समीपवर्ती जलवितरणपरियोजनाः, एक सामुदायिक भवनं, नगरनिकाय अधिकारिभिः च निर्मितम् एक वार्ड कार्यालय सहितम् अन्य परियोजनानाम् उद्घाटनं करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी वियतनाम देशस्य प्रधानमन्त्रिणा फाम मिन चिन वर्येण सह दूरभाषम् अकरोत्। प्रधानमन्त्रिणा मोदिना फाम मिन चिन इत्येतं वियतनाम देशस्य प्रधानमन्त्रिरूपेण नियुक्तये वर्धापनानि प्रदत्तानि। विश्वासं च प्रकटितं यत् तस्य उत्तममार्गदर्शने भारत वियतनाम देशयोः व्यापकी रणनीति सहभागिता सशक्ता भविष्यतीति। प्रधानमन्त्रिणा मोदिना कथितं यत् उभौ देशौ अप्रतिरुद्ध सर्वसमावेशी शान्तिपूर्णं नियमान्वितं च दृष्टिकोणं हिन्दमहासागरक्षेत्रे समानरूपेण प्रकटयतः। अत एव भारत वियतनामयोः मध्ये व्यापकी रणनीति सहभागिता क्षेत्रस्य स्थिरतायै, समृद्धये, विकासाय च नूनं योगदानं करिष्यति। सम्प्रति भारत वियतनाम उभौ अपि देशौ संयुक्तराष्ट्रसुरक्षापरिषदि सदस्यौ स्तः। कोविड विभीषिकायाः द्वितीयतरङ्गसमये वियतनाम प्रशासनपक्षतः तथा जनप्रदत्त समर्थनाय च प्रधानमन्त्रिणा मोदिना प्रधानमन्त्री चिन वर्यं प्रति धन्यवादं वितरितम्। उत्तरप्रदेशे त्रिस्तरीयं स्थानीय निर्वाचनं सम्पन्नम्। उच्चसुरक्षा सहितं 67-उत्तर-400 आसनेभ्यः मतदानानि जातानि। भारतीय जनता दलेन निर्वाचने अद्भुतं विजयम् उद्घोषितम्। 49-उत्तर-300 उपखण्डप्रमुखाः अवरोधाः निर्वाचिताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना मुख्यमन्त्रिणा योगी आदित्यनाथेन विजेतृभ्यः प्रतिनिधिभ्यः शुभशंसाः प्रदत्ताः। 75 जिला पंचायत अध्यक्ष में से भारतीय जनता पार्टी ने 73 पर अपने प्रत्याशी खड़ा किए थे, 2 अपने सहयोगी दलों को दिए थे। 73 में से भारतीय जनता पार्टी 66 सीटों पर चुनाव जीती और 1 पर भारतीय जनता पार्टी के सहयोगी दल अपना दल एस ने विजयी प्राप्त की। कुल 75 में से 67 सीटें भारतीय जनता पार्टी और सहयोगी दलों ने विजयी प्राप्त किया। प्रधानमन्त्रिणा नरेन्द्र मोदिना पंचायत निर्वाचनेषु भारतीय जनता दलस्य विजये सति उत्तरप्रदेश भारतीय जनता दलाय मंगलकामनाः दत्ताः। प्रधानमन्त्रिणा ट्वीट माध्यमेन निगदितं यत् उत्तरप्रदेशे उपखण्ड प्रमुखाणां निर्वाचने अपि @BJP UP इत्यनेन स्वपताका दर्शिता। योगी आदित्यनाथ प्रशासनस्य नीतिभ्यः, जनहितस्य योजनाभिः च जनतया लाभः प्राप्तः। एते सर्वे दलस्य विजये परिलक्षिताः अभूत्। अस्मै विजयाय दलस्य सर्वे कार्यकर्तारः प्रशंसायाः योग्याः सन्ति। जनसंख्या नियन्त्रणे विधिनिर्माण दिशि चरणधात्रीषु प्रथमं राज्यम् उत्तरप्रदेशः अभवत्। तत्र जनसंख्या नियन्त्रणाय प्रदेश विधि आयोगेन जनसंख्या नियन्त्रण विधेयक 21-उत्तर-2000 वर्षम् इति प्रारूपं विज्ञापितम्। इयं विज्ञप्तिः प्रदेशे द्विशिशुनीतिं प्रोत्साहयति। द्वाभ्यां शिशुभ्याम् अधिकेभ्यः जनेभ्यः प्रशासनयोजनासु लाभः अनुदानलाभश्च नोपलप्स्यते। 2 शिशुवतः अन्नपत्रं 4 सदस्य सीमितं भविष्यति। कस्यापि प्रशासन योजनायां लाभप्राप्तये पात्रं न भविष्यति। तथा च सेवासु आवेदनात् पदोन्नतेः स्थानीय निकाय निर्वाचनम् आयोजयितुम् अपि प्रतिबन्धः भविष्यति। विधि प्रवर्तनस्य वर्षाभ्यन्तरे सर्वे कर्मचारिणः जनप्रतिनिधयः शपथपत्रं प्रदास्यन्ति यत् ते नियमोल्लङ्घनं न विधास्यन्ति।
एकतः यत्र उत्तरभारतस्य नैकेषु राज्येषु प्रावृट्टसत्रीयवर्षा प्रतीक्षते तत्रैव बिहारस्य उत्तरवर्तीषु जलौघस्थितिः गभीरा दृश्यते। क्षेत्रेषु सञ्जातेन अतिवृष्टिपातेन विभिन्ननदीनां जलस्तरः अतिक्रान्तः, येन यत्र तत्र जलौघस्थितिः वर्धिता। सहस्रग्रामाः जलमग्नाः, मार्गाः निमग्नाः च अभवन्। शस्यानि अपि क्षतिपूर्णानि जातानि। राज्यप्रशासनस्य निर्देशं ध्यात्वा जलौघस्थितेः नियन्त्रणाय राष्ट्रिय आपत् प्रतिकार बलस्य 12 समूहाः 10 जनपदेषु उपकल्पिताः सन्ति। एते समूहाः तत्र जनपद प्रशासनेन समं सम्मिल्य साहाय्योद्धारकार्यं करिष्यन्ति। पश्चिमे चम्पारणे तटबन्धानां पतनस्य शस्यानि अपि क्षतिपूर्णानि जातानि। देहल्यां प्रावृट्टसत्रस्य प्रतीक्षा अस्ति। सम्भवतः आगामि 4 होरासु प्रावृट्टसत्रम् आगमिष्यति। अद्य विश्व जनसंख्या दिवसो वर्तते। प्रत्येकवर्षे 11 जुलाई मासे मन्यते। प्राकृतिक संसाधनानां सम्यक् दोहनं कृत्वा मानवसमाजं सर्वश्रेष्ठ विनिर्माणाय बहु आवश्यकं वर्तते, यत् विश्व जनसंख्या दिवसस्य महत्त्वं सर्वैः विज्ञातव्यानि। अद्यतनीयो दिवसः अन्तरिक्षस्य व्यावसायीकरण प्रयासेषु ऐतिहासिको दिवसो भवितुमर्हति। ब्रिटेन देशस्य महाधनी रिचर्ड ब्रेन्सन इत्यस्य वर्जिन गैट्लिक् मोहावे इति मरुप्रदेशात् अन्तरिक्षाय विश्वस्य प्रथमा ईदृशी परीक्षणयात्रा विधास्यते, यस्मिन् सम्पूर्ण चाकलदलं विद्यमानो भविष्यति। यद्देशा आकाशीया यात्रा सफला भवेत् तर्हि बिन्सन अन्तरिक्षगन्तुकानां जनानां स्वप्नपूर्तिकर्तृभ्यः अमेज़ान् संस्थायाः जेफ् बेजोस्तः टेस्ला संस्थायाः एलन मस्कतः अग्रे प्राप्स्यति। बेन्सन 5 अन्यैः सह आकाशगामिषु भविष्यति। एषा यात्रा विश्वे व्यावसायिक अन्तरिक्षपर्यटनस्य मार्गम् उद्घाटयिष्यति। एश्ले बार्टी विम्बल्डन् प्रतिस्पर्धायाः महिला एकलस्पर्धां विजितवती। अन्तिमे चरणे कठोरसङ्घर्षपश्चात् चेक गणराज्यस्य कैरोलिना पिस्लोकोवा पराजिता। पुरुष एकलस्य अन्तिमे चरणे विश्वस्य प्रथमस्थानीयः प्रतिस्पर्धी नोवाक जोकोविच इत्यनेन सह प्रथमं वारम् अन्तिमं चरणं सम्प्राप्तस्य इटलीदेशस्य माटेयो बेरेटिनी इत्यस्य स्पर्धा एकलस्पर्धां विजितवती। इंग्लैंड इटली देशयोर्मध्ये यूरोचषक प्रतिस्पर्धायाः पुरस्कारी संघर्षः 55 वर्षानन्तरं महत्याः प्रतियोगितायाः अन्तिमे चरणे प्राप्तस्य इंग्लैंड देशस्य दृष्टिः यूरोचषक पुरस्कारे। तत्रैव 33 प्रतिस्पर्धासु इटली देशस्य आकांक्षा यूरो पुरस्कारं विजेतुमस्ति। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।